अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेष अवद्यो परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तजदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे चतुर्थः फलाध्यायः, तत्र द्वितीयः उत्क्रान्तिपादः। आवृत्तिपाद आनन्तरिकः उत्क्रान्तिपादः। उपासकः उपासनमनुतिष्ठति, अनुष्ठितस्य उपासनस्य फलरूपेण पुरुषार्थेषु अत्यन्तम् उत्कृष्टं च पुरुषार्थं मोक्षरूपम् अधिगच्छति। मोक्षः नाम लोकान्तरगमनं। परमपुरुषलोके श्रीवैकुण्ठे नित्यवासः, नित्यकैङ्कर्यञ्च। यदि एषः पुरुषः एतस्मिन् मानुषदेहे विद्यमानः उपासकः उपासनफलरूपेण परमपुरुषमवाप्नोति, परमपुरुषलोकमधिगच्छति, तर्हि एषः एतस्मात् शरीरात् ऊर्ध्वम् उत्क्रमते। उद्धृत्य इतः प्रस्थितः सन् क्रमते। तर्हि क्रममाणः मार्गः कीदृशः? अन्तरिक्षलोकात् ऊर्ध्वं विद्यमानः सः मोक्षलोकः, नित्यविभूतिः। तदवाप्तिः तत्प्राप्तिः एतस्य कृते भवति चेत् एषः क्रममाणः भवति खलु। तदानीम् उत्क्रम्य गमनम् इत्याकारकं कथं सम्भवति अस्य इत्याकारिकां जिज्ञासां परिहर्तुम् इमं पादमारभ्य अस्मिन् पादे अर्थतत्त्वं निगद्य स्पष्टयति। अतः अयम् उत्क्रान्तिपादः। तत्र स च उत्क्रमणमार्गः अपि क्रमः अपि श्रुतौ एव परमपुरुषेणैव स्पष्टरूपेण उपपादितः। अतः तत्तादृशानां प्रतिपादकानां वाक्यानां विचारः अत्र क्रियते। परमपुरुषलोकमधिगच्छति इत्याकारकम् अर्थतत्त्वमपि उपनिषदेव निगदति। भगवानेव वेदवाण्या स्पष्टयति। बहवस्तु मुक्तो भवति इति चेत् इतः निर्गतः इत्येव अर्थः। इतः निर्गतः इति चेत् निर्गमनमेव मुक्तिः इत्येवं रूपेण चिन्तयन्ति। कदापि निर्गमनं मुक्तिर्न भवति।
निर्गमनं दुःखात् बहिरागमनमभूत्। तत् सुखे पर्यवसानं भवति चेदेव सः पुरुषार्थः भवति। मोक्षः अतः लोकरूपेण भवति। केवलम् इतः गमनमिति चेत् तत् दुःखान्निवृत्तिरेव भवति। सुखप्राप्तिरूपता, परमसुखप्राप्तिरूपता तु न भवेत्। अतः स्पष्टरूपेण श्रुतिः एषः जीवः इतः उत्क्रान्तः क्रमेण लोकात् लोकान्तरं गच्छन् तत्र तत्र सर्वत्रापि सत्कृतः सन् परमपुरुषलोकमेव विरजां तीर्त्वा अधिगच्छति, नित्यसुखम् अवाप्नोति, परमपुरुषस्य नित्यकैङ्कर्ये अविनाभावेन मग्नो भवति, निरतो भवति इति च उपपाद्यते। अतः तत्तादृशानां श्रुतिवाक्यानां च विचारः अस्मिन् पादे क्रियते। उत्क्रान्तिप्रतिपादकानां वाक्यानां विचारः। तदत्र प्रथमम् अधिकरणं वागधिकरणम्। वाङ्मनसि दर्शनात् शब्दाच्च अतएव सर्वाण्यनु इति सूत्रद्वयात्मकमिदमधिकरणम्। अणु इति भवति। अणु इति वा अनु तदत्र आदौ पारायणम्। अस्य सौम्यपुरुषस्य प्रयतो वाङ्मनसि सम्पद्यते। मनः प्राणे इत्यादिका उत्क्रान्तिविषया आम्नायते। तत्र किं वागिन्द्रियं मनसि सम्पद्यते उत वाग्वृत्तिमात्रम् इति संशयः। वाचो मनः प्रकृतित्वाभावात् स्वरूपलयः तत्र न सम्भवतीति वाग्वृत्तिमात्राभिप्रायं विधि पूर्वः पक्षः। राद्धान्तस्तु अकारणे सम्पत्त्यभावस्य वाग्वृत्तावपि तुल्यत्वदर्शनात् वाङ्मनसि इति वाक्स्वरूपस्यैव सम्पत्तिः शब्दाच्च स्वरूपमेव सम्पद्यते। वाङ्मनसि सम्पद्यते इति वाक्स्वरूपसम्पत्तावेव हि शब्दः न वृत्तिमात्रसम्पत्तौ अकारणे लयाभावात् सम्पत्तिशब्दः संयोगाभिप्रायः सूत्रञ्च व्याख्यातम्। अतएव सर्वाण्यनु यथो वाचो मनसि संयोगमात्रमुच्यते न तु लयः। अतएव तदानीं सर्वाणि इन्द्रियाणि वाचामनुमनसि सम्पद्यते इति वचनम् उपपन्नम्। तस्मादुपशान्ततेजाः अपुनर्भवमिन्द्रियैः मनसि सम्पद्यमानैः वाङ्मनसि सम्पद्यत वचन इति वचनवत् सम्पद्यत वचनवत् इति वागधिकरणम्। छान्दोग्योपनिषद्वाक्यम् अस्य अधिकरणस्य विषयः। अथ सौम्य इति संबोधनम्। पुरुषस्य प्रयतः पुरुषस्य प्रकर्षेण याति गच्छति यातः गच्छतः यतः गच्छतः पुरुषस्य प्रकर्षेण गच्छतः पुरुषस्य मुक्तिः इति चेत् मोक्षः एतस्मात् तप्तप्यमानात् सन्तप्यमानात् भवसागरात् एषः प्रकर्षेण निर्गच्छति। महता प्रयत्नेन
यथा कथमपि एतस्मात् संसारमण्डलात् निर्गन्तव्यमेव इति धिया परमपुरुष शरणवरणं कृत्वा शरणागतः सन् आर्तः सन् एषः उपासकः विद्यानिष्ठः ब्रह्मज्ञानी निर्गच्छति। गच्छतः एतस्य प्रयतः प्रकर्षेण गच्छतः अस्य किं भवति? अस्य वाक् मनसि सम्पद्यते। अस्य यत् वागिन्द्रियं वर्तते तद्वागिन्द्रियं मनसि सम्पद्यते, मनसि सम्पत्तिं प्राप्नोति। संपत्तिं सम्यक् पत्तिं सम्बन्धम् अवाप्नोति। संपत्तिम् अवाप्नोति इत्युक्तं मनसि सम्पत्तिः इत्येवं रूपेण उक्तं। तर्हि मनसि सम्पत्तिः इति चेत् मनसि संयोगः अथवा मनसि संयोगः लयः वाक् स्वरूपमेव अवाप्नोति। वाक् मनसि सम्पद्यते, मनस्वरूपं प्राप्नोति। यत् मनसि सम्पत्तिः वाचः मनसि सम्पत्तिः इति चेत् तदानीं वागिन्द्रियस्य मनसि संयोगः अथवा वाक् स्वरूपमेव मनः अपि आप्नोति। यदा लयं प्राप्नोति, लीनं भवति, तदानीं मनः अपि वाक्स्वरूपं प्राप्नोति इत्येवं रूपेण अवगन्तव्यं। यतोहि लयः इति चेत् यथा सृष्टिः अभूत् तथैव लयो भवति। सर्जनकाले अपि पृथिव्यादिभूतादिकं जनिं प्राप्नोति, तदन्ते जीवः एतस्मिन् पाञ्चभौतिके देहे परमपुरुषेण सह प्रवेशं प्राप्नोति। तदनन्तरमेव नामरूपाभ्यां व्याक्रियता इति नामरूपव्याकरणं भवति, एकैकं स्वरूपं भवति। एवञ्च एतादृशः विस्तृतः व्यष्टिरूपः प्रपञ्चः सृष्टो भवति। एषः जीवः परमपुरुषादेव आगतः, परमपुरुषमेव अवाप्नोति। तर्हि कथं तत्र लयं प्राप्नोति, लीनो भवति, संयोगं प्राप्नोति इति जिज्ञासावेलायां वाक्यमिदम् उपपादयति। वाङ् मनसि सम्पद्यते इति। वागिन्द्रियं मनसि सम्पद्यते। मनसि सम्पद्यते चेत् मनसि लयः मनोरूपतामाप्नोति। अथवा वाग्वृत्तिमात्रं वाङ् मनसि सम्पद्यते चेत् वाक् मनसि तिष्ठति, संयोगं प्राप्नोति। वृत्तिः इति चेत् संयोगः, स्वरूपं प्राप्नोति इति चेत् तदानीं मनसि सम्पद्यते इति लयः। अतः मनसि सम्पद्यते इति पूर्वः पक्षः। मनः मनसि वाचः वृत्तिमात्रम् इत्येवं रूपेण सिद्धान्तः, संयोगमात्रम् इत्यर्थः। यत् मनसि सम्पद्यते इत्येवं रूपेण वक्तुः पूर्वपक्षिणः अभिप्रायः मनसि लयः इति वचनमेव प्रमाणम्। मनसि सम्पद्यते इत्युक्तं मनसि संयुज्यते इति नोक्तम्। सम्पत्तिः सम्यक् पद्यते गम्यते इति सम्पत्तिः। सम्यक् पद्यते पूर्णरूपेण युक्तं भवति चेत् लयः एव भवति। यथा जलं क्षीरे लीनं भवति अथवा यथा जले क्षीरं वा लीनं भवति, नामापि न श्रूयते तथा भवति।
जलं क्षीरे संयुक्तं भूत्वा क्षीररूपतामेव प्राप्नोति, कुत्रचित् क्षीरं जले संयुज्य जलरूपतामेव प्राप्नोति। तस्य तत्र सागरे यद् कूपे तटाके वा संयुक्तं जलं क्षीरं जलरूपतामेव प्राप्नोति। चषके पात्रे भाजने विद्यमाने क्षीरे संयुक्तं चषकजलं क्षीररूपतां प्राप्नोति। अतः सम्पद्यते इत्येव तत्र प्रयोगः। तदानीं तु लयः एव खलु भवति। अतः वाक् स्वरूपं यद्वर्तते उपपादितं तदाधारेण वाचो मनः प्रकृतित्वाभावात् स्वरूपलयः तत्र न सम्भवति, वाग्वृत्तिमात्रम् इत्येवं रूपेण पूर्वः पक्षः। क्षम्यताम्, वाक् स्वरूपं न प्राप्तुं शक्नोति, सम्पद्यते इति चेत् सम्यक् पद्यते इति तत्र स्यात्, परन्तु सम्यक् रूपेण पत्तिः सम्बन्धः लयः इत्याकारकः यस्य यत् प्रकृतिः भवति तत्रैव भवति। क्षीरस्य कृते जलं प्रकृतिः, अतः तत्र लीनो भवति। अत्र मनः न हि वाग् रूपस्य एतस्य प्रकृतिः भवति। प्रकृतिस्थानं चेत् मूलस्थानं, मूलं तु न भवति। वाक् मनसा जायते इति भवति चेत् तदानीं वाक् यद्वर्तते तत्कृते मनः प्रकृतिः मूलं कारणम् आदिकारणम् इति वक्तुं शक्यते, एवं तु नास्ति। अतः तत्र लयो न भवितुमर्हति, अपि तु वृत्तिमात्रं संयोगमात्रम् इति सिद्धान्तः। सम्पद्यते इति विद्यमानत्वात् लयः इत्येवं रूपेण सिद्धान्तः वृत्तिमात्रम् इति पूर्वः पक्षः। वृत्तिमात्राभिप्रायम् इति पूर्वः पक्षः। राद्धान्तस्तु अकारणे सम्पत्त्यभावस्य वाग्वृत्तावपि तुल्यत्वदर्शनात्। अस्तु, वाचि वर्तते इति चेदपि वाचि वर्तते संयोगं प्राप्नोति इति चेत् संयोगोऽपि प्रकृतिं विना अन्यत्र न प्राप्तुं शक्नोति। वृत्तिरपि तत्र भवति। इदं तु उपपादनं लयप्रकृते, नाम एकस्मात् एकस्मिन् लीनं भवति इति कारणे लयविचारः उपपाद्यते। वृत्तिमात्रमित्युक्त्यापि प्रकृतौ एव वृत्तिः भवितुमर्हति, कारणे एव वृत्तिः भवितुमर्हति, अकारणे तु वृत्तिर्न भवति। यदि मनः कारणमेव न प्रकृतिरेव न, तत्र यथा लयो न भवति तथा वृत्तिरपि न भवितुमर्हति। अतः वदति वृत्तिविषये अपि यथा लयस्य कारणे भवितुं नार्हति इत्युक्तं, तद्वत् वृत्तिरपि कारणे न भवितुमर्हति। अकारणे लयः यथा न भवति तथा वृत्तिरपि न भवितुमर्हति। अतः स्पष्टे यद् अकारणे सम्पत्त्यभावस्य वाग्वृत्तावपि तुल्यत्वदर्शनात्। अकारणे सम्पत्तिः न भवति इत्युक्तं भवता, सत्यं, तर्हि वृत्तिरपि न भवति, तत्समानमेव एतदपि। वाङ् मनसि इति वाक्स्वरूपस्यैव सम्पत्तिः। वाङ् मनसि सम्पद्यते इति तु अत्र उपपादनं वृत्तिः न वाक्स्वरूपमेव अवाप्नोति इत्यर्थः। वाक् मनसि सम्पद्यते इत्येवं रूपेण उपपादितं। वाक् मनसि लीनं भूत्वा मनः एव वाग्रूपतां प्राप्नोति। अकारणे इदानीं कथं भवति, लीनं भवति? तत्रैव वदति, उपपादयति। कथम् उच्यते इति चेत् शब्दात्, प्रमाणस्य सत्त्वात् वयं तत् उपपादयामः। स्पष्टयति। वाग्वृत्तावपि मनसि सम्पद्यते इति वाक्स्वरूपस्यैव सम्पत्तिः। यद्
शब्दाच्च स्वरूपमेव सम्पद्यते। किं शब्दः? वाङ् मनसि सम्पद्यते इति शब्दः। सम्पद्यते इत्येव शब्दः अस्ति, संयुज्यते इति शब्दः नास्ति। सम्पद्यते इति शब्दः सम्यक् पत्तिं बन्धं योगं पूर्णरूपेण लयमेव उपपादयति। शब्दरूपस्य तत्र प्रमाणस्य सत्त्वात् तत्प्रमाणेनैव वयम् एतत् उपपादयामः। किमिति? मनसि सम्पद्यते इति चेत् मनसि लीनं भूत्वा मनोरूपतां न प्राप्नोति, वाग्रूपतां प्राप्नोति। अत एव वयं लोकव्यवहारेपि वदामः, मनसि यदासीत् तदेव बहिरागतमिति। नाम वाक् यद्वर्तते तत्कृते मूलं प्रकृतिः न भवति मनः इत्येवं रूपेण वयं चिन्तयामः, परन्तु वाग्व्यवहारस्य कृते मूलं प्रकृतिः मनः भवति। मनसि विद्यमानमेव बहिरायाति। वदामः उक्तं चेत् मनसि तत् आसीदेव इति तु स्फुटं। यदि न स्यात् मनसि तर्हि मुखेन वाग्व्यवहारेण आविष्कृतं न स्यात्। आविष्कृतं चेत् तन्मनसि आसीदेव। अतः मनः वाचः लयस्थानं भवति, मूलस्थानं भवति, प्रकृतिः भवति इत्येतदपि स्फुटं भवति। एवं प्रकृतिस्थानं तद्भवति इति दृष्ट्या एव श्रुतिः वाक् मनसि सम्पद्यते इत्येवं रूपेण उक्त्वा मनसि संयोगं प्राप्य वाग्रूपतां प्राप्नोति, मनोरूपतां प्राप्नोति इति न, वाग्रूपतामेव प्राप्नोति इत्येवं रूपेण स्पष्टयति। वाक् मनसि लयं प्राप्नोति, लीनो भूत्वा मनोरूपतां न प्राप्नोति, वाग्रूपतां प्राप्नोति इत्येवं रूपेण स्पष्टरूपेण उपपादनात् तत्र स्वरूपमेव उच्यते, सम्पद्यते इत्येवं रूपेण शब्दात् स्पष्टयति। पश्यतु, वाङ् मनसि सम्पद्यते इति वाक् स्वरूपसम्पत्तावेव हि शब्दः तत्र वर्तते, न तु वृत्तिमात्रसम्पत्तौ। कुतः? अकारणे लयाभावात्। यदि कारणं न स्यात् तर्हि लयो न भवेत्। लयः अभूत् तर्हि तत् कारणं। कस्य कृते कारणं? वाचः कारणम् इत्यर्थः। यदि वाचः कारणमेव न स्यात् तर्हि सम्पद्यते इति शब्दः एव न स्यात्। सम्पद्यते इति शब्दः अस्ति तर्हि श्रुतेः अस्मत्कृते परमप्रमाणत्वात् तत्र उपपादितम् अर्थतत्त्वं कारणे एव लयं वदति। एवञ्च मनः कारणम् इत्यर्थः। अतः अकारणे लयाभावात् सम्पत्तिशब्दः न संयोगाभिप्रायः न इति पूर्वमुक्तं खलु। तत्र न वृत्तिसम्पत्तौ अकारणे लयाभावात् सम्पत्तिशब्दः संयोगाभिप्रायः। सम्पत्तिशब्दः संयोगाभिप्रायः नास्ति, अपि तु लयाभिप्रायः एव। कारणे एव लयः इत्येवं रूपेण स्फुटत्वात् अतः सूत्रमपि व्याख्यातं। वाक् मनसि सम्पद्यते कुतः? दर्शनात् शब्दाच्च इति। एवमेव अस्मत्कृते दर्शनादपि हेतोः लोकव्यवहारेपि दृश्यते, एवञ्च शब्दोऽपि तत्रैव अस्ति इत्यर्थः। अत एव सर्वाणि अनु, अत एव एवं रूपेण विद्यमानत्वादेव, नाम मनसः कारणत्वादेव हेतोः सर्वाणि अन्यानि इन्द्रियाणि वाचम् नाम सर्वाणि मनः अनुधावति, सर्वाणि अनुगच्छन्ति इत्यर्थः। सर्वाणि इन्द्रियाणि अनुगच्छन्ति। कमनुगच्छन्ति? मनः अनुगच्छन्ति। कुतः? मनः कारणम् इत्यर्थः। अत एव वाचो मनसि संयोगमात्रं यथो वाचो मनसि संयोगमात्रमुच्यते न तु लयः। अत एव तदानीं सर्वाणि इन्द्रियाणि मनसि सम्पद्यते। वाचं वागिन्द्रियम् अनुसृत्य मनसि सम्पद्यते।
मनसि सम्पत्तिं प्राप्नोति इति वचनम् उपपन्नं भवति। तस्मादुपशान्ततेजाः पुनर्भवमिन्द्रियैर् मनसि सम्पद्यमानैः वाङ् मनसि सम्पद्यते इति वचनवत् सम्पद्यत वचनवत्। तस्मादुपशान्ततेजाः एषः सर्वमपि परिपूर्णरूपेण परित्यज्य प्रवृत्त्यादिकं निखिलमपि परित्यज्य उपशान्ततेजाः स्वकीयप्रभावादिकम् एतत् सर्वमपि शान्तं कृत्वा, यतोहि एषः ब्रह्मज्ञानी विद्या प्रभावात् पूर्णरूपेण परमपुरुषे एव लीनः, अतः अन्यप्रवृत्तिभ्यः सर्वाभ्यः अपि निवृत्तो भवति। एवम् उपशान्ततेजः सर्वाणि इन्द्रियाणि अपुनर्भवम् इन्द्रियैः मनसि सम्पद्यमानैः एषः सर्वैः अपि इन्द्रियैः मनसि संयुक्तो भूत्वा कीदृशं मनः तत् मनसि सम्पत्तिं प्राप्य पुनः एषः भवितुमेव अर्हः न भवेत् तथा अवस्थां प्राप्नोति, अपुनर्भवं प्राप्नोति। पुनर्भवति चेत् पुनः जन्म प्राप्नोति, अपुनर्भवं प्राप्नोति चेत् पुनर्भवितुमर्हो न भवति। एवं रूपेण एषः मनसि सम्पद्यमानैः सर्वैः इन्द्रियैः सह अपुनर्भवतां प्राप्नोति, अपुनरावृत्तिस्वरूपतां प्राप्नोति, नाम मोक्षम् अधितिष्ठति इत्यर्थः। इति एतैः सर्वैः अपि अनुगतः एव एषः गच्छति इत्यर्थः। नाम इन्द्रियैः सर्वैः अपि सहितं, यतोहि इन्द्रियादिकं नास्ति तर्हि गमनमेव न भवति खलु। सर्वाणि इन्द्रियाणि चेत् सर्वाणि कर्मेन्द्रियाणि सर्वाणि ज्ञानेन्द्रियाणि च येभिः सर्वैः अपि सहितः एषः जीवः इतः निर्गच्छति इत्येवं रूपेण उपपादनात् तत्र इदं मनः इत्याकारकं प्रकृतिस्थानं कारणस्थानं लयस्थानम् इत्येवं रूपेण स्फुटरूपेण अस्मत्कृते अवगतं भवति, ज्ञातं भवति। अत्र वाचम् उद्दिश्य वाग् उद्दिश्य तत् लयं प्राप्नोति इत्युक्तं। केवलं तदेकमेव न, अन्यान्यपि सर्वाण्यपि इन्द्रियाणि तत्र लयं प्राप्नोति इत्यर्थः। तद्लयं प्राप्नोति इति चेत् तत् कुत्र प्राप्नोति? मनसि लयं प्राप्नोति। तदनन्तरमेव मनः तत्र लयार्थं गच्छति, नाम अग्रे येनं जीवं नयति इत्यर्थः। नाम एभिः सर्वैः अपि संवृत्तः युक्तः अयं जीवः एतस्मात् शरीरात् बहिः निर्गच्छति इत्यर्थः। नाम इन्द्रियादिकमपि अत्रैव दृश्यन्ते खलु, अत्रैव भवन्ति खलु इति चेत् एतत्तु स्थूलमिन्द्रियं, सूक्ष्मरूपेण इन्द्रियं तु कारणमिन्द्रियं। तैः सर्वैः अपि कारणरूपैः इन्द्रियैः सहितः एव एषः गच्छति। इदं तु केवलम् इन्द्रियस्य स्थानम्, इदमेव इन्द्रियं नास्ति। इन्द्रियं तु सूक्ष्मरूपम् इन्द्रियम्, एतत् स्थानमाश्रित्य अवतिष्ठते, स्वीयं कार्यं करोति, यावत्पर्यन्तम् एतस्मिन् शरीरे भवति। यदा च एषः जीवः निर्गच्छति तदानीं येभिः सहितः एव सः गच्छति। नाम भूतसूक्ष्मैः सह शरीररहितः अपि न गन्तुं शक्नोति, पाञ्चभौतिकदेहेन सहैव गच्छति, परन्तु स्थूलः पाञ्चभौतिकः देहः अत्र परित्यक्तो भवति, सूक्ष्मदेहेनैव एषः अग्रे सरति। अतः येभिः इन्द्रियैः सहैव गच्छति। अतः कारणे एतस्मिन् मनसि सम्पत्तिम् अवाप्य लयं प्राप्य एकरूपतां प्राप्य इतः गच्छति इत्येतदेव योग्यम् उपपादनम् इति तत्तादृशम् अर्थतत्त्वं स्पष्टयति। वाङ् मनसि दर्शनाच्छब्दाच्च अत एव सर्वाण्यनु इति वागधिकरणम्। प्रश्नद्वयं वर्तते।
श्रीमते रामानुजाय नमः। तत्र प्रश्नद्वयं वर्तते। वाङ् मनसि सम्पद्यते इति पुनः तद् वागेव भवति इति कथं निश्चीयते? तत्र प्रमाणं किं? ततः परं कारणे कार्यं लीयते चेत् कारणस्वरूपमेव प्राप्नोति, अतः कथं तत्र कार्यस्वरूपं प्राप्नोति इति उक्तं। किं कार्यं स्वरूपं? वाक् कार्यस्वरूपं, मनः कारणस्वरूपं। कार्यस्वरूपः वाक् मनसि सम्पद्यते। मनसि सम्पद्यते चेत् लीनो भवति। तद् तत् प्राक् वागेव भवति इति उक्तं खलु। वाग् कार्यस्वरूपं सत्यम्, उभयम् एकमेव खलु। एकरूपं भवति इति चेत् अभिन्नं भवति उभयमपि। कारणे लयं प्राप्तं चेत् कारणं कार्यम् उभयमपि एकमेव। अतः तत् गमनम् अपेक्षितं खलु। अतः तत्स्वरूपं प्राप्य तत् गच्छति। तर्हि सर्वं समेत्य गच्छति इत्युक्तं खलु। उक्तं वागिति, वागित्यनेन उपलक्षणविधया अन्येषामपि सर्वेषां ग्रहणं। केवलम् एकमेव सम्पत्तिं न प्राप्नोति, सर्वमपि प्राप्नोति, परन्तु तत्र वागिति तु एकं प्रोक्तं। वाक् सम्पद्यते इति कुत्र? मनसि। नाम तत् कारणं खलु, तस्मादेव खलु एतत् सर्वमपि बहिः प्रवृत्तिं प्राप्नोति। अतः सर्वाणि अनुगच्छन्ति इत्याकारकं वाक्यं तु वर्तते। तद्वाक्यस्य आधारेण वाग् एकमेव इति न, अन्यान्यपि सर्वाण्यपि अत्रैव लयं प्राप्नोति इत्येवं रूपेण उक्तत्वात् तत् वक्तुं शक्यते। एवञ्च इतः गच्छति जीवः, गमनवेलायां तु एषः निराधारः गन्तुं न शक्नोति, आश्रयस्थानमपेक्षितम्। अतः भूतसूक्ष्मरूपमेव तस्य कृते शरीररूपेण भवति। अत एव सूक्ष्मशरीरः गच्छति। सूक्ष्मशरीरम् इति चेत् केवलम् आश्रयस्थानं पाञ्चभौतिकं भूतसूक्ष्ममेव न भवति। गमनादिकं भवितव्यं चेत् तदानीं तदर्थं सामर्थ्यमपेक्षितं। तत्सर्वं तु इन्द्रियेषु एव वर्तन्ते, कर्मेन्द्रियेषु ज्ञानेन्द्रियेषु च। अतः तैः सर्वैः अपि सम्मिलितः एषः मनः योग्यरूपेण सूक्ष्मरूपतामवाप्य निर्गच्छति इत्येवं रूपेणैव वक्तव्यम्। अतः मनः एवञ्च इन्द्रियाणि इदुभयमपि भिन्नम् इत्येव न, तथा एकरूपतामवाप्य सम्पत्तिं प्राप्य गच्छन्ति इत्येवं रूपेण उपपादयति इत्यर्थः। कुतः तत्र वाग् इति व्यवहारः? नाम मनः इत्येव साधु खलु। मनः इत्येव तदपि अस्ति, अग्रे आयाति। मनः अपि अनुगच्छति इत्येवं रूपेण भवति। स्वरूपं तु तत्र वाग् मनसि लीयते चेत् कारणस्वरूपम् एव प्रधानः खलु, तदेव तत्र। परन्तु गमनं श्रवणम् इत्यादि निखिलमपि सामर्थ्यम् एतेषु इन्द्रियेषु वर्तते। अस्तु, एषः गच्छति चेत् तदानीं कथं वाक्स्वरूपं प्राप्नोति चेत् केवलं वाक्स्वरूपं न, सकल इन्द्रियस्वरूपमपि प्राप्नोति। सत्यं। तदानीमेव एतत् गन्तुं प्रवृत्तं भवति। गमनमपेक्षते। इदानीम् उत्क्रान्तिपादः, उत्क्रान्तिसमये कीदृशं स्वरूपं प्राप्नोति चेत् क्रमणं भवितुमर्हति? क्रमणं तु इन्द्रियस्वरूपं प्राप्नोति चेदेव। अतः कार्यस्वरूपेणैव खलु गमनं, क्रमणं। कार्यरूपत्वं नास्ति चेत् क्रमणं न भवति। अतः वाक् स्वरूपं प्राप्नोति इत्युक्तं, न तु मनस्वरूपं प्राप्नोति इति। अतः इति अयमभिप्रायः तत्र इति। अत्र वागधिकरणं परिपूर्य तदग्रे मनोधिकरणं सर्वेन्द्रिययुक्तस्य मनसः संयोगरूपा प्राणे सम्पत्तिः। मनः अनन्तरं प्राणे संयुक्तं भवति। यावत्पर्यन्तं प्राणानाम् उत्क्रान्तिः न भवति तावत्पर्यन्तम् एतदन्तः विद्यमानानि इन्द्रियाण्यपि बहिर्न निर्गच्छन्ति। यतोहि प्राणाः एव, मुख्यप्राणः एव एतेषां सर्वेषां कृते सामर्थ्यप्रदायकः वायुविशेषः।
अत एव सः गच्छति चेदेव एतेषामपि गमनं निष्क्रियता शरीरस्य पाञ्चभौतिकस्य एतस्य स्थूलशरीरस्य इत्यादिकं सर्वमपि सम्भवति। तत्पूर्वमपि एतद् आगतमासीत् प्राणविद्यायां। तदिदानीम् अत्र मनः कुत्र संयोगं प्राप्नोति इति दर्शयति। यत् सर्वेन्द्रिययुक्तं मनः यत् प्राणे सम्पत्तिं प्राप्नोति, तर्हि प्राणरूपतां प्राप्नोति वा तत्र इति चेत् न, प्राणे लयो न, अपि तु प्राणे संयोगः। तत्कथमिति उपपादि तन्मनः प्राणे तन्मनः प्राण उत्तरात् इति एकसूत्रात्मकम् इदं प्राणाधिकरणम्। मनः प्राणे